आपण श्रवण करत आहात भवानी स्तोत्र. नमामि त्वरितां देवी सुन्दरां सुभगां सुकां नानारूपधरामाद्यां सर्वप्राणिहिते रतां षट्चक्रपुत्रनिलयां सहस्रारालयां परां नागरूपां कुण्डलिनीं अम्बादेवीं नमाम्यहं. सोऽहं मन्त्रमयीं धीरां जपाजपरूपिणीं सर्वबीजमयीं शक्तिं अम्बादेवीं नमाम्यहं. ऐं बीजां वाग्भवां वाणीं वाग्गोचरमण्डलां वाचस्पतिनुतां शक्तिं अम्बादेवीं नमाम्यहं. क्लीं कामबीजचलनां चतुर्वर्णकृतालयां कामे कल्पितकन्दर्पां अम्बादेवीं नमाम्यहं. सर्वसिद्धिं जननीं सकलागमसेवितां सामीप्यदायिनीं शक्तिं अम्बादेवीं नमाम्यहं. नवाक्षरपरां शान्तां षोडशाक्षरमीरितां द्विपञ्चाशन्मातृरूपां अम्बादेवीं नमाम्यहं. कल्पतितां विष्णुमायां बिन्दुत्रयकृतालयां षट्कोणकोणमध्यस्थां अम्बादेवीं नमाम्यहं. वर्तुलं भैरवयुतां अष्टवर्णैश्च युग्मकां शूलवर्गाष्टकयुतां अम्बादेवीं नमाम्यहं. चक्रराजमयीं मन्त्रां सर्वचक्राणि सेवितां वेदाक्षरनुतां नीलां अम्बादेवीं नमाम्यहं. सप्तस्वैर्गीयमाणां मूर्छाग्रामैर्निसेवितां तालनाट्ये कृताह्लादां अम्बादेवीं नमाम्यहं. रजोरूपमयीं कालीं कालनिद्राप्रवर्तकां विष्णुनेत्रास्य नीलयां अम्बादेवीं नमाम्यहम्.